अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्रराज्ये सम्भाजीनगर पनवेल मुम्बै इत्येतेषु स्थानेषु कुर्यात् निर्वाचनप्रचारयात्राः। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड्गेः अथ राहुल गान्धिः अपि कुर्यातां स्वदलाय निर्वाचनप्रचारम्। झारखंड राज्ये अद्य अमित शाहं योगिनम् आदित्यनाथं च समेत्य भाजपा इत्येतस्य दलस्य नेतॄणां प्रचारकार्यं तीव्रगत्या प्रवर्तमानम्। झारखंड मुक्ति मोर्चा इत्येतत् समेत्य संयुत्याः अन्य दलानि अपि सन्ति प्रचारसंलग्नानि। दिल्ल्यां महापौर अथ उपमहापौर इत्येतयोः पदयोः निर्वाचनम् अद्य। आप अथ भाजपा इत्येतयोः राजनीतिकदलयोः भवेत् स मुख्यम्। संख्याबलस्य न्यूनतायां सत्यामपि भाजपादलेन प्रत्याशिनः उद्घोषिताः। श्रीलङ्कादेशे संसदीयनिर्वाचनाय मतदानमद्य। सपाद 200 प्रतिनिधीनां चयनार्थं प्रातः 7 सायं 4 यावत् भवेत् मतदानम्। भारतेन 20-20 क्रीडाशृङ्खलायां तृतीयायां स्पर्धायां दक्षिणाफ्रीकादलं पराजितम्। शृङ्खलायां स्पर्धाद्वयं विजित्य अग्रत्वं भजते भारतदलम्। विदेशेषु शतस्पर्धाजेतृषु द्वितीयं दलं संवृत्तं भारतम्। भारतीय जनता पार्टी इति दलस्य वरिष्ठः नेता अथ प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्रराज्ये निर्वाचनप्रचारं कुर्यात्। तत्र हि असौ मुम्बै स्थिते सम्भाजीनगरे रायगढ़-जनपदे च अनुक्रमं 3 जनसभाः सम्बोधयेत्। राष्ट्रियजनतान्त्रिकसंयुतिसमर्थने च मतदानार्थं जनान् अध्यर्थयेत्। अवधेयं यत्र महाराष्ट्रे सर्वेषु अपि विधानसभासनेषु एकस्मिन्नेव चरणे नवम्बर मासस्य 20 दिनाङ्के मतदानम् अनुष्ठास्यते। तदनु परिणामाः नवम्बर मासस्य 23 दिनाङ्के घोषयिष्यन्ते। झारखंड विधानसभा निर्वाचनस्य प्रथमे चरणे ह्यः 43 आसनेषु मतदानं शान्तिपूर्णरीत्या सम्पन्नम् अभवत्। अत्र चरणे 74 महिलाः समेत्य 83,600 प्रत्याशिनः निर्वाचनसङ्गरे सन्ति, येषां भाग्यं मतदानात् परं मतदानाङ्कनयन्त्रे सुरक्षितं जातमस्ति। तावत् ह्यः मतदानप्रतिशतता 65 इत्यतः अपि अधिका अंकितं गता। एतदर्थं नक्सल दुष्प्रभावितक्षेत्रेषु अपि विशिष्य मतदानानुष्ठानम् इति समाकल्यते। झारखंड राज्ये प्रथमचरणात्मकं निर्वाचनं सम्पन्नतां गतं। तावत् तत्र द्वितीयचरणात्मकनिर्वाचनाय प्रचाराभियानं चरमं स्पृशति। तत्र हि निर्वाचनप्रचारक्रमे भाजपादलस्य वरिष्ठः नेता अथ केन्द्रीयः गृहमन्त्री अमित शाहः अद्य झारखण्डराज्यस्य गिरिडीह गाण्डेय डुमरीति विधानसभासनेषु जनमतं प्राप्तुं जनसभाः सम्बोधयेत्। ध्येयं यत् झारखण्डराज्ये द्वितीयचरणात्मकनिर्वाचनाय 38 आसनेषु नवम्बर मासस्य 20 दिनाङ्के मतदानं भविष्यति इति। भाजपा इत्येतस्य दलस्य राष्ट्रीयः महासचिवः तरुण चुग इत्येषः कांग्रेस दलाध्यक्षस्य मल्लिकार्जुन खड्गे इत्येतस्य कथनमालक्ष्य कठोरां प्रतिक्रियां कृतवान्। असौ उक्तवान् यत् खड्गे इत्येषः कदाचित् विस्मृतवान् अस्ति यत् 70-300 अनुच्छेदस्य अथ 35A इत्येतस्य अनुच्छेदस्य पुनः प्रवर्तनं संभवं नास्ति इति। विवेकहीन नेतृत्व की महापरिक्रमा में फंसे हुए खड़गे साहब भूल गए हैं कि अब 370 और 35 से वापस नहीं आ सकते, और कांग्रेस को स्पष्ट करना चाहिए कि उनका 370 और 35 से पर क्या स्टैंड है। 370 और 35 से खत्म होने के बाद डॉक्टर भीमराव अंबेडकर जी का संविधान यहां लागू हुआ। देश के नागरिकों पर हमला करने वाले, देश के नागरिकों की हत्या करने वाले लोगों को बख्शा नहीं जाएगा, उन्हें कठोर सजा दी जाएगी। भारतीय जनता पार्टी इति दलस्य राष्ट्रीय अध्यक्षः अथ केन्द्रीय मंत्री जेपी नड्डा मुम्बै महानगरे आयोजितस्य प्रतिष्ठितानां चिकित्सकानां
अभियन्त्रीणादीनां च सम्मेलनस्य अध्यक्षतां कृतवान्। कार्यक्रमं सम्बोधयन् जेपी नड्डा प्रशासनद्वारा प्रवर्तिताः योजनाः प्रशंसितवान्। अथ भारते प्रवर्तितां मेक इंडिया इति योजनां परिवर्तनकारित्वेन प्रतिपादितवान्। सहैव आयुष्मान् भारत योजनायाः उल्लेखं कुर्वन् असौ उक्तवान् यत् अनया योजनया देशस्य प्रत्यपि निर्धनः निःशुल्कं चिकित्सासौविध्यं प्राप्नोति। विदेशमन्त्री डॉक्टर एस जयशंकरः दिल्ल्यां सऊदी अरेबिया देशस्य विदेशमन्त्रिणा प्रिंस फैसल बिन फरहान अल सऊद इत्यनेन समं द्विपक्षीयोपवेशनं कृतवान्। अत्रान्तरे देशद्वयमन्तरा विभिन्नैः प्रकरणैः सममेव शिक्षादानप्रदानं सामाजिक-सांस्कृतिकसहयोगं च उद्दिश्य चर्चा समाचरितं गता। Our partnership is premised on progress and focused on the future. Today, I'm glad to host you and your delegation to the second meeting of the Committee on Political Security, Social and Cultural Cooperation under our Strategic Partnership Council. We have maintained, I think, a good tempo of high-level engagements and coordination across the multilateral forum. The Indian community in Saudi Arabia is 2.6 million strong, and I take the opportunity to thank you for ensuring their welfare and for their comfort. तत्रैव भारत फिलीपीन्स देशयोः राजनयिकसम्बन्धानां 75-वर्षपूर्तिमुपलक्ष्य नवदिल्ल्याम् आयोजिते एकस्मिन् कार्यक्रमे विदेशमन्त्री डॉक्टर एस जयशंकरः उपस्थितः अभवत्। अत्रान्तरे असौ अवदत् यत् भारत फिलीपीन्स देशयोः सम्बन्धाः लोकतान्त्रिकमूल्येषु आधारिताः सन्ति, अथ अनारतं सुदृढाः अपि जायमानाः सन्ति। ध्येयं यत् फिलीपीन्स देशः भारतस्य एक्ट ईस्ट इति नीतेः अभिन्नाङ्गत्वेन अस्ति। तावत् विदेशमन्त्री एस जयशंकरः गतदिने दिल्ल्याम् आयोजिते जर्मन राष्ट्रीय दिवस समारोहे उपस्थितः अभवत्। अथ समारोहं सम्बोधयन् विदेशमन्त्री कथितवान् यत् प्रवर्तमानवर्षे भारतं जर्मन वैज्ञानिकसहयोगस्य 50तमीं वर्षपूर्तिं परिपालयति। विदेशमन्त्री एतदपि उक्तवान् यत् भारत जर्मनीति देशयोः सम्बन्धाः गतेषु कतिपयवर्षेषु भूयोऽपि सुदृढाः सञ्जाताः। दिल्ल्यां महापौर अथ उपमहापौर इत्येतयोः पदयोः निर्वाचनम् अद्य जायेत। एतदर्थम् आप अथ भाजपा इत्येतयोः राजनीतिकदलयोः संघट्टः भवेत्। तावत् संख्याबलस्य न्यूनतायां सत्याम् अपि भाजपादलेन पदद्वयार्थं प्रत्याशिनौ उद्घोषितौ स्तः। नवयोः महापौरोपमहापौरयोः कार्यकालावधिः अग्रिमपञ्चमासावधिकः भवेत् इति ध्यातव्यम्। नवंबर मासस्य 20 दिनाङ्कतः 28 दिनाङ्कं यावत् गोवानगरे 55तमस्य भारतीयान्ताराष्ट्रियचलच्चित्रमहोत्सवस्य आयोजनं भविष्यति। आयोजनमेतदालक्ष्य केन्द्रीयसूचनाप्रसारणराज्यमन्त्री डॉक्टर एल मुरुगन इत्यसौ अचिराद् उक्तवान् अस्ति यत् चलच्चित्रमहोत्सवे एतस्मिन् क्रमे पुनरपि क्रिएटिव माइंड्स ऑफ टुमोरो, फिल्म बाजार, सिनेमेला इत्येतेषाम् ऐषमः संस्करणं विशेषाकर्षणत्वेन भविष्यति इति। एतैः वस्तुतः भारतीयान्ताराष्ट्रियचलच्चित्रमहोत्सवे उदीयमानप्रतिभान्विताः किंवा चलच्चित्रजगता सम्बद्धाः च जनाः परस्परं विशेषतः संयुक्ताः भविष्यन्ति। देशे प्रथमवारम् अग्रिमवर्षस्य फेब्रुवरी मासस्य 5 दिनाङ्कतः 9 दिनाङ्कं यावत् सम्बद्धस्य वेब सम्मेलनस्य नवदिल्ल्यां समायोजनं भविष्यति। केन्द्रीयमन्त्री मुरुगन इत्यसौ तावत् एतदपि निगदितवान् यत् एतस्मिन् आयोजने प्रसारणक्षेत्रेण सम्बद्धाः देशविदेशानां महत्त्वपूर्णजनाः तत्र सहभागितां करिष्यन्ति इति। राजधान्यां दिल्ल्याम् अद्य प्रभृति 43तमं भारतीयान्ताराष्ट्रियं व्यापारमेलकं समारभते। इंडिया ट्रेड प्रमोशन ऑर्गेनाइजेशन इति संस्थानेन आयोज्यमानं देशस्य बृहत्तमं व्यापारमेलकमेतत् नवंबर मासस्य 27तमं दिनाङ्कं यावत् भारतमण्डपम् इति परिसरे आयोजयिष्यते। संयुक्तराज्यामेरिका देशस्य नवनिर्वाचितः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः ऐतिहासिकविजयस्य अनन्तरं तत्र अग्रिमविदेशमन्त्रिरूपेण फ्लोरिडा राज्यस्य सीनेट् सदस्यं
मार्को रूबियो इत्येतं नामितं कृतवान्। संयुक्तराज्य अमेरिकादेशस्य फ्लोरिडा राज्ये लब्धजन्मा 53-वर्षीयः मार्को रूबियो इत्येषः डोनाल्ड ट्रम्प इत्येतस्य निकटवर्तिषु अन्यतमः अस्ति। तत्रैव संयुक्तराज्य अमेरिकादेशस्य नवनिर्वाचितः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः स्वीयमन्त्रिपरिषदः सदस्यानां घोषणां कृतवान्। असौ फ्लोरिडा इत्यस्य काङ्ग्रेस् सदस्यं मैट गेट्स् इत्येतं संयुक्तराज्य अमेरिकादेशस्य अटॉर्नी जनरल इत्येतस्मै पदाय नामितम् अकरोत्। सहैव डोनाल्ड ट्रम्प इत्येषः पूर्व काङ्ग्रेस् सदस्यां लेफ्टिनेंट कर्नल तुलसी गबार्ड इत्येतां संयुक्तराज्य अमेरिकादेशस्य राष्ट्रीय गुप्तचरसंस्थायाः निदेशिकारूपेण उद्घोषितवान्। श्रीलङ्कादेशे ऐषमः संसदीय निर्वाचनमुद्दिश्य सज्जताः सम्पूरितं गताः। अद्य प्रातः 7:00 तत्र मतदानं समारब्धं स्यात्। तावत् राष्ट्रपतिः अनुराकुमारा दिसानायके इत्येषा निर्वाचने बहुमतम् अवाप्तुं सर्वात्मना प्रयतते। तत्र हि श्रीलङ्कादेशे निर्वाचनायोगस्य अध्यक्षानुगुणं मतगणना सायं सपादे 4:00 समारब्धा। सायं 4:00पर्यन्तमेव भवेत्। क्रिकेट क्रीडायाः 20-20 प्रारूपसमन्वितायां चतुस्पर्धा संवलितायां श्रृङ्खलायां भारत दक्षिणाफ्रीकादेशयोः मिथः ह्यः क्रीडिता तृतीया स्पर्धा भारतीयदलेन रोमाञ्चकरीत्या 11 धावनाङ्कैः विजिता। 20-200 धावनाङ्करूपं लक्ष्यम् अनुसरता दक्षिणाफ्रीकादलेन 8-200 धावनाङ्काः एव समर्जिताः। एवं भारतीयदलेन श्रृङ्खलायाः तृतीयापि स्पर्धा 11 धावनाङ्कैः विजिता। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।